समासस्य समास वाक्यमिति समासो वा शक्तमेव न भवति लाक्षणिकं च न भवति इति कृत्वा तस्य अर्थः एव नास्ति। वृत्त्यार्थबोधकत्वं हि अर्थवत्वं, तादृश अर्थवत्वं तत्र नैव अस्ति इति कृत्वा पूर्वसूत्रेण नैव प्राप्तं, पूर्वसूत्रेण अप्राप्ते पुनः समासग्रहणं करोति इति कृत्वा अत्र समासग्रहणं विध्यर्थमेव इति तेषां पक्षः। अर्थवत्वं हि वृत्तिमत्वं, वृत्तिमत्वं नाम शक्तिलक्षणान्यतरवत्वं। वृत्तिश्च द्विधा, स्वयमेव वदति। अर्थवत्वं हि वृत्तिमत्वं, वृत्तिश्च द्विधा, शक्तिर्लक्षणा वा न च समासे न च सा समासे अस्ति। सा नाम वृत्तिः, न च सा वृत्तिः समासे नास्ति इति तेषां पक्षः। अतः समासग्रहणं नियमार्थम् इति यदुक्तं तद् न स्वारसिकम् इति नैयायिकपक्षतः पूर्वपक्षः। गृहीतं वा? इदानीं समाधानं वदति। अत्रेदं वक्तव्यम्। सिद्धान्ते तावद् एकार्थी भावाभ्युपगमात् वृत्तिर्नास्ति इति बाधितमेव। अत्र वस्तुतः अत्र किञ्चित् सिद्धवत्कृत्य उच्यते। अत्र यद् वक्तव्यं तत् ग्रन्थकर्त्रा वैयाकरणसिद्धान्तोन्मज्जनम् इति नामके स्वकीये ग्रन्थे विस्तरेण प्रतिपादितं। तस्यैव व्याख्यानमस्ति भूषणसारः इति। श्लोकरूपेण वैयाकरणसिद्धान्तोन्मज्जनम् इति नाम्ना एकः श्लोकात्मकः ग्रन्थः भट्टोजीदीक्षितः निर्मितवान्। तत्र तस्य व्याख्यानमस्ति भूषणं, तस्य सारः भूषणसारः इति। तत्र समासशक्तिविचारे महान् विस्तृतः विचारः कृतः। तदर्थस्य तत्रस्य एकस्य अंशस्य संक्षेपं कृत्वा वदति। कुतः व्यपेक्षायां के दोषाः, एवं एकार्थीभावश्च सिद्धवत् एकार्थीभाव अस्वीकारे को दोषः, कस्मिन् कस्मिन् अर्थे भेदः आयाति, कानि कानि सूत्राणि अधिकानि कर्तव्यानि इति तत्र चिन्ता कृता। इदानीं किम् उच्यते? एकार्थीभावः समासे अस्ति इति सिद्धवत्कृत्य उच्यते। कुतः अत्र प्रतिपादनीयः अंशः विलक्षणः। कौमुद्याः खलु व्याख्यानं चलति। इदानीम् एकार्थीभावविषये आलोचना क्रियते चेत् विषयान्तरे गच्छति इति कृत्वा सर्वस्मिन् तदर्थं बहु विचारः कर्तव्यः इति कृत्वा अत्र समासे एकार्थीभावो वर्तते। अस्माभिः इदं तु सिद्धं, कौमुद्यवस्था प्रभृति अस्माकं प्रसिद्धमेव। कुतः मया उक्तं खलु, नैयायिकं प्रति खलु समाधानम् उच्यते। सः झटिति किं ब्रूयात्? मम मते एकार्थीभावो नास्ति इति झटिति ब्रूयात्। अतः मया एकार्थीभावः अङ्गीक्रियते इत्येतावन्मात्रेण ग्रन्थो न सिद्ध्यति। अतः अत्र एकार्थीभावः साधनीयः। अत्र या न्यूनता तां न्यूनतां भूषणसारे ग्रन्थकारः पूरयित्वा अत्र एकार्थी भवता अनिच्छतापि अत्र एकार्थीभावः स्वीकर्तव्य एव इति तत्र व्यवस्थापयति। तम् अंशं सिद्धवत्कृत्य मनसि कृत्य एकार्थीभाव अस्वीकारे बहवो दोषाः सन्ति इति कृत्वा तान् दोषाः, अतः अस्वीकारे दोषः अस्ति इति कृत्वा नैयायिकेन एवं प्रश्नः कर्तुं न शक्यते, मम एकार्थीभावो नास्ति इति वक्तुं न शक्यते। अनिच्छतापि त्वया एकार्थीभावः अङ्गीकर्तव्य एव इति साधयित्वा उच्यते। सिद्धान्ते तावत् अतएव सिद्धान्ते इति पदं प्रयुक्तं। सिद्धान्ते इति पदस्य इदमेव स्वारस्यम्, अत्र साधनीयमित्यर्थः। तदर्थं यः विचारः ग्रन्थान्तरे वक्ष्यामि इति। सिद्धान्ते तावत् एकार्थीभावाभ्युपगमात् वृत्तिर्नास्ति इति बाधितमेव। मम तु तत्र एकार्थीभावो वर्तते, विशिष्टशक्तिरस्ति इति कृत्वा वाक् यथा पदं शक्तं तथा समासोऽपि शक्त एव। शक्तत्वात् तस्य अर्थवत्वं प्रसिद्ध्यति, अर्थवत्वात् तस्य पूर्वसूत्रेण सिद्धिः, अतः नियमार्थता इति मया यदुक्तं तत् स्वारसिकमेव। सिद्धान्ते तावत् एकार्थीभावाभ्युपगमात् वृत्तिर्नास्ति इति बाधितमेव इति मयैव केवलं नोच्यते। मीमांसकाः अपि यद्यपि मदुक्तम् अर्थं सम्पूर्णं न स्वीकुर्वन्ति, वैयाकरणोक्तं सम्पूर्णम् अर्थं स्वीकुर्वन्ति, परन्तु अर्धभागे तेषाम् अनुमतिरस्ति। अस्मिन् अर्धे उच्यमाने अर्धे अंशे तेषाम् अनुमतिर्लभ्यते। तेषां यथा पदं शक्तं भवति तथा वाक्यमपि शक्तं। वाक्यं तेषां मध्ये वाक्यं शक्तं नास्ति, परन्तु वाक्यं वृत्तिमद्भवति इति अङ्गीकुर्वन्ति। मम तु वाक्यं यथा लाक्षणिकं तथा शक्तमपि भवति इति विशेषः। वैयाकरणमते वाक्येपि शक्तिरस्ति, मीमांसकानां मते वाक्ये शक्तिः कुत्रापि न भवति, परन्तु वाक्ये लक्षणाम् अङ्गीकुर्वन्ति।
वाक्यलक्षणाम् अङ्गीकुर्वन्ति। सर्वत्रैव हि वाक्यार्थः लक्षणेत्यभिधीयते। अत्रैव अस्ति खलु सर्वत्रैव हि वाक्यार्थो लक्ष्ये एवेति च स्थितम् इति। कुतः तेषाम् अयं पक्षः इत्युक्तौ इदानीं पश्यन्तु। एकम् अर्थवादस्थलं वदामि। मीमांसा खलु देवासुराः संयुक्ताः आसन् इति एकं प्रकरणम् आरभ्यते। मन्त्रः सम्पूर्णः मास्तु, प्रकरणं वदामि। देवासुरयोः युद्धः आरब्धः। तस्मिन् सन्दर्भे इन्द्रः देवानां राजा बुद्धिमान् योग्यश्च एवम् आलोचयति, यदि दौर्भाग्यवशात् वयं पराजिता भवेम, राक्षसाश्चेत् जेष्यन्ति अस्मान्, तर्हि अस्माकं भोजनमपि न दद्युः। कुतः पराजितानां तु स्थितिः अत्यन्तं कठिना भवति। यस्य हस्ते राज्यमस्ति स एव खलु अन्नादिकं दद्यात्। देवाः यदा जेष्यन्ति तदा राक्षसानाम् एतादृशी बाधा नास्ति। ते भोजनादिषु क्लेशं न जनयन्ति, अधिकारं न दास्यन्ति, परन्तु इतरक्लेशं न जनयन्ति। तदेव खलु एतेषां देवत्वं, तेषां राक्षसत्वम्। अतः इन्द्रः पूर्वम् आलोच्य किं कृतवान्, किञ्चित् यदि वयं पराजिता भवेम, अस्माकं क्लेशः भवति इति कृत्वा किञ्चित् धनराशिं स्वीकृत्य वयं रक्षयामः, धनराशिं पूर्वमेव रक्षयामः। यदि अनन्तरम् अस्माकं किमपि न दास्यन्ति चेदपि अनेन धनराशिना वयं जीविष्यामः इत्यभिप्रायेण कश्चन धनराशिः स्वीकृतः। धनराशिं स्वीकृत्य अग्नये आददुः। सर्वे मिलित्वा इदं कस्मै दातव्यम्, इदं रहस्यं धनं खलु, एकस्य निकटे स्थापनीयं। कस्य निकटे स्थाप्यते चेत् सौकर्यं भवति इत्युक्तौ सर्वे मिलित्वा अग्निश्चेद् योग्यः अग्नये दद्युः, अग्नये ददातु, अग्निः इदं धनं सम्यक् रक्षयति, यदा अपेक्षते चेत् तदा दास्यति अस्माकम् इति चिन्तयित्वा सम्पूर्णं धनराशिं तस्मै ददुः। सः ओम् इति सर्वेषां प्रभावशात् अङ्गीकृतवान्। सः कालः गतः, युद्धोऽपि सञ्जातः, भाग्यवशात् देवाः एव जिताः। पुनः एतेषामेव गवर्नमेंट फार्म् जातं, देवानामेव गवर्नमेंट चलति। यदा पुनः धनस्य अपेक्षा पूर्वं स्मर्यते खलु, भवतां निकटे धनं दत्तं खलु, तदानय इति अग्निं यदा पृच्छन्ति, सोऽपि धनलोलुभः कः न भवति। भवद्भिः धनं न दत्तम् इति तेन उक्तं, धनं न दत्तम् इति। सर्वे तावत् धनं दृष्ट्वा कस्य मतिः सम्यक् भवति। अग्निरपि एवमेव, अग्नेरपि भ्रमः, मतिः एवं जाता। किमपि धनं मह्यं केनापि न दत्तं, किमपि नास्ति, मम निकटे नास्ति नास्ति चेत् एवं वादो जातः। वादे सर्वे मिलित्वा तां ताडितवन्तः। युद्धं जातं, युद्धे अग्निं सर्वे मिलित्वा। तद्वशात् तत्काले यदा रोदनं भवति तदा अश्रुः आगच्छति, नेत्राभ्याम् अश्रुश्रवणं जातं। तद् अश्रुश्रवणमेव रजतमभवत् इति कथा। रजतमस्ति खलु, सिल्वर्। तत् ताडनकाले अग्निरोदनवशात् अश्रुपातः यः जातः, सः अश्रुपात एव रजतमभवत् इति कथा। अस्य कोऽपि सम्बन्धः अस्ति तथा। किञ्च अग्नि इदं तु यज्ञप्रकरणम्। अग्नेः स्तुतिः कर्तव्या। स्तुतिसमये अग्निरेव यस्मै आहुतिं दास्यामि स एव चेत् धनलोलुभः, तस्मै आहुतिं दातुं मम मनः भवति वा? प्रकट्यकस्य कः अर्थः? अत्र शब्दार्थः आलोच्यते चेत् विपरीत एव अर्थः भवति। अतः अत्र वाक्यलक्षणः इत्युक्तम्। अत्र शब्दात् यः अर्थः प्रतीयते तेन कोऽपि उपयोगो नास्ति, सः अर्थः नाभिमतः। कथावेदायां सर्वे श्रद्धया शृण्वन्ति, परन्तु कथायां तात्पर्यमेव नास्ति। अयमेव अर्थवादः इत्युच्यते। अत्र वाक्ये लक्षणं स्वीकुर्वन्तु। कुतः अत्र बर्हिषि रजतन्नदेयम् इति वस्तुतः विधिवाक्यं। यज्ञे किमपि दानं करोतु, रजतदानं न कर्तव्यम् इति। रजतदानं न कर्तव्यम् इत्युक्तौ इदानीं सिल्वर् गोल्ड् मध्ये यस्य निकटे रजतमधिकमस्ति स एव खलु बलवान् खलु। दानसमये सिल्वर् प्लेट् दास्यति चेत् अहं स्वीकृत्य भवान् तद् सामान्यं
इदं किम् अस्माभिः ताम्रं वा दीयते चेत् तथा सन्तोषं न प्राप्नुवन्ति खलु। संज्ञापनपात्रमपि उपनयनकाले कीदृशं दातव्यमिति बालोऽपि कीदृशं वाञ्छति, तस्य एतादृशं रजतपात्रमेव देयं। सामान्यं प्रतिनित्यम् उपयुज्यमानं ताम्रपात्रं दीयते चेत् तस्य न तस्य पित्रोरपि सन्तोषो न भवति। मूर्खः कन्फ्यूस् अस्ति, ताम्रपात्रं ददाति इति खलु दूषयति। तेन स्वकीय ऐश्वर्य केन अनेकैः कारणैः यदा रजतदानं तु प्रसक्तं, सुवर्णं तु तावत् दातुं न शक्यते। रजतं मध्यस्थमस्ति खलु। सुवर्णं तु 1 ग्रामेव दद्युः, रजतं तु किञ्चित् अधिकं दातुं शक्यते स्व स्टेटस् दर्शयितुं। तदा श्रुतिः किं करोति, रजतं मा देहि इत्युक्तौ कस्यापि मनः नाङ्गीकरोति। मम स्टेटस् अनुसारेणेव खलु अहं कार्यं करोमि इति। अतः तत्र श्रुतिः किं चिन्तयति, रजते हेयबुद्धिः सम्पादनीया। रजतं नाम किं मन्यसे, रजतं नाम अश्रुवशात् उत्पन्नः पदार्थः, तदत्यन्तं नीचम् अस्पृश्यम् इति बुद्धिः तस्मिन् संजननीया चेत् रजत येन केनापि प्रकारेण रजतं न देयम् इत्यत्र एव वाक्यस्य तात्पर्यं। बर्हिषि रजतं न देयम् इत्यत्र रजतनिन्दायां तात्पर्यम्। इदानीम् अग्नेः ताडनं जातं वा, अग्निः धनं चोरितवान् वा इत्यत्र कस्यापि तात्पर्यं नास्ति। परन्तु अयमर्थः कुत्र लब्धः, यः निन्दा वा प्रशस्तिर्वा यः अर्थः उच्यते तत् वाक्ये कुत्रापि नोक्तः। बर्हिषि रजतं न देयम्, अस्य च पूर्वकथायाः कः सम्बन्धः इत्युक्तौ पूर्वां सम्पूर्णां कथां स्वीकृत्य ते एकं पदैकवाक्यता इति पदम् इति वदन्ति, अन्यथा केषाञ्चित् वाक्यम् इदं सर्वं वाक्यं मिलित्वा एकम् अर्थम् उपस्थापयति इति कृत्वा अवश्यं तेषां वाक्ये तु अयं तु शक्त्या, अयमर्थः शक्त्या बोधयितुं न शक्यते, तात्पर्यगत्या इममेव अर्थम् एते किं वदन्ति, आलङ्कारिकाः व्यञ्जना इति शब्देन व्यवहरन्ति। एते व्यञ्जनां लक्षणेष्वेव अन्तर्भाव्य किं वदन्ति, वाक्ये लक्षणा वर्तते। लक्षणया सर्वत्र अर्थवादैः शब्दैः कदाचित् स्तुतिः क्रियते, कदाचित् निन्दा क्रियते। अत्र स्तुतौ वा निन्दायां वा तात्पर्यं न तु वस्तुकथायां। कथायां तात्पर्यं वस्तुतः यस्मिन् देवत्वबुद्धिरस्ति सः एव वयं यथा व्यवहरामः तथा अस्मद्वत् व्यवहरति चेत् तत् स्वारस्यं नास्ति खलु। अतः कथायां स्वारस्यं न, कथया यः अर्थः वक्तव्यः, प्रशंसा वा निन्दा वा, अयं प्रशंसारूपः अर्थः निन्दारूपः अर्थः कथं लभ्यते, लक्षणैः लभ्यते। इदं च किं सर्वं वाक्यमेव खलु, वाक्यसमुदाय एकं वाक्यं न। अतः सर्वत्रैव हि वाक्यार्थः लक्ष्ये एवेति च स्थितम्। कुत्र लक्षणं न सम्भवति अर्थवादे, कुत्र किं नास्ति, कुत्र नास्ति इति तद् एकं वदतु। भवता रामो गच्छति भवता एवं प्रष्टव्यं, अर्थवादस्थलं दर्शितम्, अत्र तु सर्वत्रैव हि वाक्यार्थः इति योजितं। सर्वत्र नाम रामो गच्छति इत्यपि वाक्ये, तत्र सर्वत्रैव इति वाक्यस्य रामो गच्छति इति वाक्यमपि न। सर्वत्र नाम सर्वत्र अर्थवादेषु इत्यर्थः। सर्वत्र अर्थवादेषु वाक्यार्थः लक्ष्ये एवेति च स्थितम् इति योजनीयम्। रामो गच्छति इत्यत्र यत्र अनुपपत्तिप्रतिसन्धानं नास्ति तत्र किमर्थं लक्षणा कर्तव्या, सोऽपि तद्बुद्धिमान् एव खलु। अवगतं वा? भवतां प्रश्नः एवं भवेत्, लोके सर्वत्रैव हि वाक्यार्थः नाम सर्वविधः इति। तत्र प्रकरणं तदीयग्रन्थे पूर्वापर्यं द्रष्टव्यं खलु। एकस्मिन् अर्थवादाश्च चतुर्विधः, भूतार्थवादः, अभूत एवम् अनेके प्रकाराः सन्ति। सर्वत्र अर्थवादेषु इत्यर्थः। अर्थवादप्रकरणं चलति, अर्थवादप्रकरणे सर्वत्र सर्वे भोजनार्थम् आगच्छन्तु इत्युक्तौ अत्र उपविष्टाः सर्वे इति खलु अर्थः। अन्यत्र विद्यमानाः सर्वे पदार्थाः सर्वे आगच्छन्ति वा? न आगच्छन्ति। प्रकरणवशात् सर्वशब्दार्थः ग्राह्यः, अत्र प्रकरणवशात् सर्वशब्दार्थः अर्थवादसमुदायः इत्यर्थः। भवतु अस्माकं सर्वो वा भवतु अल्पो वा भवतु, तत् किमपि भवतु, प्रकृते अस्माकं तावन्मात्रेण अर्थः सिद्ध्यति। वाक्यं नैयायिकापेक्षया मीमांसकः विलक्षणं वदति। किं? वाक्यमे पदमेव शक्तं न, अपि तु वाक्यमपि वृत्तिमद् भवति। वाक्ये अपि वृत्तिर्भवति। यदि शक्तिर्नास्ति
सौकर्यं चेत् वाक्यं पदं यथा वृत्तिमत् तथा वाक्यमपि वृत्तिमदेव लक्षणा इति अन्या कथा तद् अतः वाक्ये वृत्ति तद् येन मीमांसकेन तु एकं स्टेप् नीचे गत्वा लक्षणा स्वीकृता मया उच्यते तत्र वाक्ये शक्तिर्भवति मम रामो गच्छति इति वाक्ये शक्तिर्नास्ति वस्तुतः तत्रापि वक्तुं शक्यते भाष्यकाराः वदन्ति यदत्राधिक्यं स वाक्यार्थः इति मञ्जूषादिषु विस्तरेण निरूप्यते अस्माकं यः विशेष इदानीं पूर्वमुक्तं संसर्गमर्यादया इति संसर्गमर्यादया भासते इति अत्र पदार्थयोः विशेषणविशेष्यभावः अस्ति खलु वाक्यं यदि वाक्यस्य किमपि कार्यं न वैयाकरणानां पक्षः अत्यन्तं स्वारसिकः कुतः पदस्यैव कार्यं वाक्यस्य किमपि कार्यं नास्ति चेत् वाक्यस्य प्रयोगः किमर्थम् इदानीं पदैः पदार्थाः उपस्थापिताः संसर्गमर्यादया तेषां संसर्गोऽपि गृहीतः परस्परं सम्बन्धः तर्हि वाक्यस्य किं कार्यम् इत्युक्तौ वाक्यस्यापि किञ्चित् कार्यं कर्तव्यं खलु तदा भाष्यकाराः एव वदन्ति पतञ्जलयः वदन्ति यदत्राधिक्यं स वाक्यार्थः यदवशिष्टं तद् वाक्यस्य अर्थः किम् अधिकं किम् अवशिष्टम् इत्युक्तौ रामो गच्छति इत्यनेन रामः इत्यनेन कारकम् उपस्थापितं गच्छति इत्यनेन क्रिया उपस्थापिता तस्य इदानीम् अनयोः क्रियाकारकयोः कश्चन सम्बन्धः अस्ति कः विशेषणविशेष्यभावः विशेषणविशेष्यभावः अस्ति खलु विशेषणविशेष्यभावः वाक्ये वाक्यादेव प्रतीयते इति कृत्वा सर्वत्र यथा समासे एव शक्तिर्न अस्माकं रामो गच्छति इति वाक्येपि शक्तिरस्ति विशेषणविशेष्यभावार्थबोधने शक्तिरस्ति नाम यत् पदेन न बुध्यते तद् वाक्यं चेत् करोति तत् वाक्ये शक्तिरस्ति एव तथा वाक्ये शक्तिर्नास्ति इति किमर्थं वक्तव्यम् अत्र मीमांसकानां नैयायिकापेक्षया मीमांसकानां पूर्वपक्षः अधिकः भवति तेषाम् अभिहितान्वयवादः अन्विताभिधानवादः इति अनेके वादाः सन्ति तत् प्रकृते नोत्थम् इति कृत्वा विषयान्तरमेव भविष्यति तेषाम् एवं विशेषणविशेष्यभावे शक्तिः कल्पयितुं न शक्यते इति ते वदन्ति तदर्थं तु मञ्जूषादिग्रन्थाः तत्र विचारं कुर्वन्ति अयं केचन अंशाः सन्ति खलु केचन अंशाः कदापि न शाम्यन्ति तेषाम् अशान्तिरेव अलङ्कारः अतः वादः खलु शास्त्रम् इदानीं वैयाकरणपक्षे एव जेष्यति चेत् तर्कशास्त्रं कदापि नश्येत् पूर्वमेव नश्येत् बुद्धेः खलु तर्काप्रतिष्ठानात् तर्केण नाम बुद्ध्या यम् अंशम् आलोचयामः मदीयपक्षम् अन्यः खण्डयति चेत् सः मम अलङ्कारः एव वस्तुतः कुतः तदीयखण्डनम् अन्यः इतोपि वैयाकरणः आगत्य खण्डयिष्यति एकस्य वैयाकरणस्य पक्षम् एकः नैयायिकः खण्डितवान् इतोपि बुद्धिमान् आगत्य तं पक्षं खण्डयति अनेन बुद्धेः अलङ्कारो जातो वा दूषणं जातं वा अलङ्कारः एव जातः अतः तार्किकेषु अंशेषु नाम बुद्ध्या आलोच्यमानेषु अर्थेषु कश्चन कञ्चित् सिद्धान्तं खण्डयति चेत् अलङ्कारः एव न दोषः परन्तु खण्डनं तु युक्तिसहं प्रमाणेन सह युक्त्या सह खण्डनीयम् इति विवेकः यत्किञ्चित् तुच्छं तन्न गौरवाद् इत्यादिकं न वक्तव्यं हेतुः प्रदर्शनीयः सद्धेतुना तत् खण्डनीयं चेत् इष्टं स्वीकर्तव्यम् अत्र नैयायिकरीत्या उच्यते तदपि न बहुपटवान् न कृत्तधितसमासाश्च इति सूत्रे सम्यगेव भवदीयपक्षः समासः अर्थवान् एव नैयायिकानां पक्षः समासः अनर्थकः एव इति इदानीम् इदमपि मया उच्यते इदानीम् अस्माभिः तस्य तं प्रति समासः अर्थवान् इत्युक्तौ झटिति नैयायिकः मम समासः अर्थवान् इति स्वीकरोति वा न स्वीकरोति तदीयग्रन्थपठने पुनः तदीयग्रन्थपठनवेलायां समासः निरर्थकः इत्येव पठनीयः तदा एव स्वारस्यकं कुतः तत् त्यक्त्वा गम्यते चेत् अग्रे भवतां पङ्क्तीनां समन्वयो न भवति तस्य स्वारस्य सापि आलोचनैव अतः केवलम् एतद्रीत्या इयं या प्रणाली एकस्य प्रणाली अन्यस्य तद् प्रणाली चेत् दोषाय नास्ति अथ नैयायिकरीत्या उच्येत इदानीं किं पृच्छति कृत्तधितसमासाश्च इति सूत्रे समासग्रहणं वैयाकरणानुसारेण पाणिनिना न कृतं नैयायिकानाम् एव पक्षं मनसि कृत्य तेन समासपदं प्रयुक्तम् इत्युक्ते इदम् अतीव तुच्छम् अथ नैयायिकरीत्या उच्यते नाम सूत्रे समासग्रहणं कथम् उच्यते नैयायिकरीत्या उच्यते पाणिनिना खलु अत्यन्तं विलक्षणं
अथ नैयायिकरीत्या उच्यते तदविना बहुपटवः इत्याद्यसिद्धेः लक्ष्यैकचक्षुष्कः। अहं तु लक्षणैकचक्षुष्कः। इदमेव अस्माभिः ह्यः चिन्तितम्। अर्थवत्सूत्रस्य लक्ष्यद्वयम् असाधारणं। किं तत्? इत्थडबित्थादिः बहुपटवः इति। इदानीं भवन्तः समासस्य अनर्थकत्वं वदन्ति चेत् बहुपटवः इति शब्दः पूर्वसूत्रस्य असाधारणं लक्ष्यं वर्तते। इदानीं बहुपटुशब्दस्य इदानीं समासः निरर्थकः इति यथा उच्यते, केवलं समासो निरर्थको वा वृत्तिसामान्यं निरर्थकं वा? इत्युक्तौ एकार्थीभावं नाङ्गीकरोति इति कृत्वा सर्वे वृत्तयः निरर्थकाः इत्येव तेन वक्तव्यं। कुतः पदे एव शक्तिः, समुदाये कुत्रापि शक्तिर्नास्ति इति कृत्वा बहुपटुः इत्यपि समुदायः प्रकृतिप्रत्ययसमुदायः समुदाये तस्य तदपि पदमेव अस्ति। बहुपटुरित्येव शक्तं पदं, प्रकृतिरपि एकं पदं, प्रत्ययोपि एकं पदम् इति कृत्वा तदपि वाक्यं। यथा राजपुरुषः इति पदं तथा बहुपटुः प्रकृतिप्रत्यय रामः इत्यपि पदं तस्य। राम कुतः शक्तं पदमिति यस्य मते रामः, रामासु तदपि पदं, रामौ इत्यपि एकं पदं। रामौ इति पदं न, रामः सु इति रामः इत्यपि वाक्यं, रामः इत्यपि एकं वाक्यं, रामौ इत्यपि एकं वाक्यं। कुतः? शक्तं पदं, पदसमुदायो वाक्यं। राम प्रकृतिरपि शक्तमस्ति, प्रकृतिरपि शक्ता वर्तते, प्रत्ययोपि विभक्ति संख्यादिषु प्रत्ययोपि संख्यादिषु शक्तं वर्तते इति कृत्वा तादृशशक्तपदसमुदायो वर्तते इति कृत्वा रामः इत्यपि एकं वाक्यं भवति, पदं न। अस्माकं तु रामः इति एकं पदं, तन्मते रामः इति वाक्यं भवितुमर्हति। राम इति प्रकृतिरेव पदं, सु इति प्रत्यये एव पदम्, इदं रामः मिलित्वा तद् वाक्यं भविष्यति, इदं ते अङ्गीकुर्वन्ति इति चेत् तथा बहुपटवः इत्यादि न सिद्ध्येत्। अतः इदानीं समासे अर्थो नास्ति इति वदता त्वया अवश्यं तद्धितवृत्तावपि अर्थो नास्ति इति वक्तव्यं। पदे एव शक्तिरस्ति, विशिष्टे शक्तिर्नास्ति इति स्वीकर्तव्यं। तर्हि बहुपटवः इत्यस्य तद्धितघटितस्यापि अर्थो नास्ति इति वक्तव्यम्। अर्थो नास्ति चेत् पूर्वसूत्रेणापि पूर्वसूत्रेण तु अर्थवत् शब्दस्वरूपस्यैव प्रातिपदिकसंज्ञा विधीयते इति कृत्वा समासस्य यथा अर्थो नास्ति तथा तद्धितप्रत्ययेरपि अर्थो नास्ति इति त्वया अङ्गीक्रियते चेत् बहुपटवः इति न सिद्ध्यति। पूर्वसूत्रेण तस्य तु पूर्वसूत्रेण एव समासः कर्तव्यः। कुतः? तत् न तद्धितार्थं नापि समासः, अपि तु अर्थवत् शब्दस्वरूपमात्रं, अतः पूर्वसूत्रेण एव कर्तव्यं। तस्य च अर्थो नास्ति त्वन्मते इति कृत्वा पूर्वसूत्रेण समासे एवं वक्तुं न शक्यते समासस्तु निरर्थकः, तद्धितप्रत्ययस्तु सार्थकः इति त्वया वक्तुं न शक्यते। वैलक्षण्यबीजं पृच्छामि। वृत्तिः समासोऽपि वृत्तिः, तद्धितप्रत्ययोऽपि वृत्तिः। अत्र चेत् विशिष्टे शक्तिरङ्गीक्रियते चेत् तत्र किमर्थं नाङ्गीक्रियते इति झटिति पृच्छामि। अतः समासे शक्तिर्नास्ति इति एकवारम् उक्तं चेत् तद्धितप्रत्यये कृत् प्रत्यये सर्व पञ्चस्वपि वृत्तिषु किं शक्तिर्नास्ति, पदमेव तत्र बोधकम् इति प्रकृतिरेव तत्र लक्षणया विशिष्टार्थस्य बोधकः, प्रत्ययः तादृशार्थस्य तात्पर्यग्राहकः इति सर्वत्र वक्तव्यं। तथा उच्यते चेत् समुदायस्य अर्थो नास्ति इति, बहुपटु इति समुदायस्य अर्थो नास्ति इत्यागतं। समुदायस्य अर्थाभावे पूर्वसूत्रेण, अत्र तु पूर्वसूत्रेण प्रातिपदिकसंज्ञा कर्तव्या, तन्न सिद्ध्यति इति महान् दोषः आयाति इति कृत्वा अत्र सूत्रे पाणिनिना नैयायिकानां पक्षं स्वीकृत्य एवं सूत्रं प्रणीतम् इति तु वक्तुं न शक्यते। बहुपटुः इति शब्दं तु स्वयं जानाति सः सूत्रकारः। अस्माकम् अज्ञानकल्पनापेक्षया तत्र एवं नियमः व्याख्यातारः वदन्ति। इदानीं विरोधः आगतः, विरोधे सति एकस्य अज्ञानम् एकस्य ज्ञानमेव खलु विरोधपरिहारः। एकस्य अज्ञानम् एकस्य ज्ञानं, तदा एव विरोधः परिहार्यते। इदानीं कस्य अज्ञानं कल्पनीयम् इत्युक्तौ ऋषेः अज्ञानं कल्पनीयं वा व्याख्यातुः अज्ञानं कल्पनीयं वा? किं वरं? व्याख्यातुः अज्ञानकल्पने ऋषेः प्रामाण्यं स्थिरं भवति। अतः ऋषिरेव अप्रामाणिकः इति स्यात्, शास्त्रम् अप्रमाणं स्यात्। अतः कस्य अज्ञानं कल्पनीयम् इत्यपि अस्माभिः आलोचनीयम्। इदानीं वदति नैयायिकः तद्धितग्रहणं तद्विशिष्टपरं कृत्तद्धितसमासः भवतु। अत्र बहुपटवः इत्यत्र पूर्वसूत्रेण प्रातिपदिकसंज्ञा मास्तु, कुतः तस्य अर्थो नास्ति। परन्तु कृत्तद्धितसमासश्च इति द्वितीयसूत्रेण बहुपटुशब्दस्य प्रातिपदिकसंज्ञा भवतु, परन्तु तद्धितान्तं नास्ति खलु इति पृष्टे
तत्र सूत्रकारेण अन्तशब्दः प्रयुक्तो वा न प्रयुक्तः। भवन्तः खलु वदन्ति अर्थशब्दस्य अनुवृत्तिं कृत्वा इति। मम मते तत्र अर्थवत्पदस्य अनुवृत्तिर्नास्ति। कुतः? कृदन्तस्य अर्थो नास्ति, तद्धितान्तस्य अर्थो नास्ति, नापि समासस्य अर्थो नास्ति इति कृत्वा अर्थवत्पदस्य अनुवृत्तेरपि प्रयोजनं नास्ति इति कृत्वा अर्थवत्पदस्य अनुवृत्तिः न क्रियते। तद्धितशब्दः तद्धितपर एव, तद्धितविशिष्टः इत्यर्थः। तद्धितवैशिष्ट्यं च पूर्वत्वसम्बन्धेन वैशिष्ट्यं खलु वक्तव्यं। तद्विशिष्टः, तद्धितग्रहणं तु तद्विशिष्टपरं, तद्धितयुक्तम् इत्यर्थः। तत् पूर्वं युक्तं वा परं युक्तं वा इति बहुत्र कदाचित् परयुक्तं भवतु, कदाचित् पूर्वयुक्तं भवतु। कुतः? इदं प्रश्नस्तु स्वारसिकः। कुतः? तत्र समास अर्थवत्पदस्य अनुवृत्तिः इति खलु पूर्वं चिन्तितम्। इदानीम् अर्थवत्पदस्य अर्थो एतेषां त्रयाणामपि अर्थो नास्ति, अर्थवत्पदस्य अनुवृत्तादपि प्रयोजनं नास्ति, सम्भवोऽपि नास्ति खलु। तेषाम् अर्थो नास्ति इति कृत्वा नैयायिकरीत्या अत्र अर्थवत्पदस्य अनुवृत्तिः कर्तुं न शक्यते। यदा कर्तुं न शक्यते किं जातम्? एवं तद्धितग्रहणे कृत्तद्धितसमासाश्च इत्यत्र। कृत्तद्धित इति तद्धितशब्दः तद्धितान्तपरो नास्ति, अपि तु तद्धितविशिष्टपरः। तद्धितविशिष्टपरः, तद्धितविशिष्टस्तु स एव। कुतो नागतः? इदानीं तदेव मया तदेव खलु उक्तं, सम्यक् श्रोतव्यं। तद्धितान्तः इत्यर्थः भवता कथम् उक्तः? अर्थवत्पदमस्य अनुवृत्त्या। इदानीं नैयायिकपक्षे स्थित्वा अर्थवत्पदस्य अनुवृत्तिः कर्तुं न शक्यते। कुतः? समासश्चेत् अर्थवान् भवति, कृदन्तश्चेत् अर्थवान् भवति, तद्धितान्तश्चेत् अर्थवान् भवति, तदा अर्थवान् इति पदस्य अनुवृत्तिः कर्तुं शक्यते। समासे अर्थवत्वं नास्ति, तद्धितान्ते अर्थवत्वं नास्ति, कृदन्ते अर्थवत्वं नास्ति चेत् अर्थवत्पदस्य अनुवृत्तिरपि न भवति इत्यर्थः। सम्भवेव नास्ति चेत् अनुवृत्तिः किमर्थं कर्तव्या? न कर्तव्या। किमर्थं कर्तव्या? कर्तुमेव न शक्यते, विरोधः इति कृत्वा अर्थवत्पदस्य अनुवृत्तिर्नास्ति। अर्थवत्पदस्य अनुवृत्तिर्नास्ति चेत् तदन्तविधिर्मास्ति। भाषणं मास्तु, परस्परं भाषणं मास्तु अन्ते। एतद्विषये चिन्तयन्ति चेत् सम्यगेव, परन्तु छात्राणां ब्रह्मास्त्रमस्ति। एतद्विषये चिन्त्यते इति यदुच्यते खलु, तद् ब्रह्मास्त्रमस्ति। तत् किमपि तस्य उपरि प्रहारो न भवति। भवतु। किमुच्यते? अतः तद्धित अर्थवत्पदस्य अनुवृत्तिरेव वक्तुं न शक्यते। तर्हि तद्धितशब्दः तद्धितपर एव, यथा श्रुतमेव स्वीकर्तव्यं। तर्हि तद्धितान्तं वा इत्यर्थः उच्यताम्। इदानीं किं ब्रूयात्? केवलस्य तद्धितस्य संज्ञायां प्रयोजनाभावात् तदन्तपरम् इति। मया तदन्तपरता नोच्यते, अपि तु तद्विशिष्टपरता उच्यते। तद्विशिष्टं तदन्तमपि भवति, तद्विशिष्टं तदन्तमपि भवति। तद्विशिष्टपरत्वं किमर्थमुच्यते? बहुपटुः इत्यस्यापि सङ्ग्रहः यथा स्यात्, यथा सङ्ग्रहः स्यात्, भवतापि तस्य अर्थः भवता महता क्लेशेन तस्य वाक्ये शक्तिः कल्प्यते भोः। तदपेक्षया अहम् अत्र अर्थवत्पदस्य तदर्थं भवता किं कर्तव्यम्? उत्तरसूत्रे अर्थवत्पदस्य अनुवृत्तिरपि कर्तव्या। अनुवृत्तिं स्वीकृत्य विशिष्टे शक्तिरपि स्वीकर्तव्या। अहम् अर्थवत्पदस्य अनुवृत्तिं न करोमि, तस्य अर्थं च न कल्पयामि, केवलं श्रूयमाणस्य तद्धितशब्दस्य तद्विशिष्टपरत्वं वदामि, अस्यापि सङ्ग्रहो भविष्यति इति ब्रूयात्। तदा वदति पचतकी खलु, पचतकी। इदं तु इदं वैयाकरणस्य ब्रह्मास्त्रमस्ति। इदं नैयायिकमते अर्थवत्पदस्य आवश्यकता अस्ति वा? न, उत्तरसूत्रे नास्ति। उत्तरसूत्रेपि पूर्वसूत्रेपि व्याकरणरीत्या उत्तरसूत्रार्थमिति उक्तं। पूर्वसूत्रे किमर्थम् इति? पूर्वसूत्रे स्पष्टार्थः। पूर्वसूत्रे केवलं वृत्त्यार्थः पूर्वसूत्रे अपेक्षते। कुतः? अधातुः अप्रत्ययः इति बोधनेन इह किञ्चित्रपो इति न्यायः। अस्माकं मतेपि इदानीम् उत्तरार्थमिति यदा उच्यते, उत्तरार्थं चेत् उत्तरे कृत्तधितसमास पूर्वसूत्रे प्रयोजनं नास्ति, उत्तरसूत्रे एव प्रयोजनमस्ति चेत् उत्तरसूत्रे एव कर्तुं शक्यते खलु। पूर्वसूत्रे किमर्थं कृतं? तदर्थमुच्यते इह किञ्चित्रपो न्यायः। यद्यपि अत्र असाधारणं प्रयोजनं लभ्यते, परन्तु किञ्चित् प्रयोजनमस्ति। अधातुः अप्रत्ययः इति पर्युदासेन अर्थवत्वं यल्लब्धं, तदपेक्षया अन्यः अर्थकः वृत्त्यार्थबोधकत्वम्। अधातुः अप्रत्ययः धातुभिन्नः धातुसदृशः अर्थवान् इत्युक्तौ केवलम् अर्थवान् स्यात्, वृत्त्यार्थबोधकत्वम् इत्यर्थः कथं सिद्ध्यति? अधातुः अतः पूर्वसूत्रेपि यद्यपि उत्तरार्थमिति वदतः ममापि पक्षे, पूर्वसूत्रेपि किञ्चित् प्रयोजनमस्ति। किं तत्?
वृत्त्यार्थबोधकत्वं सः अंशस्तु अर्थवत्पदाभावे न सिद्ध्यति अतः प्रशंसायां मतुम् इति वदन्ति खलु प्रशंसायां विशेषज्ञः इत्युक्तौ शब्दाधिकारं स्वीकृत्य अत्र अन्येव अर्थः उच्यते इति विशेषः अत एव शब्दरत्नकारः इदं द्वयं खण्डयित्वा नूतनमेव अर्थं वदति समीचीनं पचतकी इदं तु इदानीं दीक्षितः ब्रह्मास्त्रप्रयोगः तत्र यदि किञ्चित् प्रभवति न्यायस्य प्रवृत्तिः भविष्यति चेत् उत्तरसूत्रे अर्थवदिति पदस्य अनुवृत्तिः गमिष्यति भविष्यति तर्हि उत्तरसूत्रे स्वीकारः नास्ति अर्थवदिति पदस्य उत्तरसूत्रे स्वीकारः नास्ति कुत्र नास्ति नैयायिकरीत्या नैयायिकरीत्या नास्ति तन्मते नाकुः तत्र तु उत्तरसूत्रे अनुवृत्तिः भवान् कल्पयति यस्य तत्र अनुवृत्तिं कृत्वा विशेषणं वक्तुं सम्भवः अपेक्षते वा न वा यस्मिन् मते सम्भवो नास्ति तत्र अर्थवत्पदम् उक्त्वापि प्रयोजनं नास्ति इति कृत्वा एव तत्र स्वरितत्वमपि नास्ति इति ज्ञायते नैयायिकरीत्या आलोच्यते चेत् स्वरितत्वं तु पाठाधीनं खलु स्वरित अतएव भाष्यकारैः किमुच्यते स्वरितेन स्वरितत्वप्रयुक्तं शब्दस्वरूपम् अधिकृतं बोध्यमिति नो अर्थः शब्देन स्वरितेन अधिकं कार्यम् इत्यर्थः स्वरितेन अधिकारः अधिकं कार्यम् अधिकारः इति व्याख्यायते शब्दरत्नेन व्याख्यातम् अधिकं कार्यं नाम अधिकं नाम यदिष्यते तत् क्रियते तत्र यद्यपि स्वरितत्वं श्रूयते चेदपि तत्र वृत्त्या अर्थबोधकत्वम् अर्थवत्वं वक्तुमेव तत् इदानीम् एकं तेलुगुभाषायाम् एवं वदन्ति अश्वः अस्ति खलु अश्वः जलं न पिबति कश्चित् किमर्थं न पिबति मदीयः अश्वः मया यथा उच्यते तथैव कर्तव्यम् इति कश्चन आश्विकः पुरुषः नीत्वा जलस्य समीपे स्थापितवान् किमपि करोतु अश्वः जलं न पिबति भवता कियत्पर्यन्तं सामर्थ्यं भवति भवान् अश्वस्य रक्षकः इति कृत्वा अश्वं गृह्णीयात् ताडयेत् भवान् जलसमीपं नयेत् तावत्पर्यन्तं भवती वाक्यं शृणोति ततः परं जलं पातव्यमिति यः विषयः आगच्छति खलु भवान् किमपि करोतु सः अश्वः जलं न पिबति कुतः तद्वदेव इदं खलु भवता तावत्पर्यन्तमेव सामर्थ्यं जलपर्यन्तं नेतुं सामर्थ्यं भवति तत्र तस्य विरोधो नास्ति कुतः जलपर्यन्तं नेने जलपानं नास्ति गमनमस्ति गमनमिष्टमेव यद्यदिष्टं तत्सर्वं कृतं यदनिष्टं जलपानं तत् केनापि प्रकारेण न करोति तद्वत् अर्थवत्पदस्य स्वरितत्वप्रतिज्ञानमस्ति इति कृत्वा भवता तत्र इदं क्रियते चेदपि शब्दः समर्थो नास्ति तस्य अर्थः एव नास्ति समासस्य अर्थः एव नास्ति चेत् अर्थवान् समासः इत्युक्तौ अप्रसिद्धम् वन्ध्यापुत्रः इति वद्यातः वन्ध्यापुत्रः इति वदेव भविष्यति इति कृत्वा समासः अर्थरहितः इति व्याख्यानम् अथ नमस्कारः महोदय अथ नैयायिकरीत्या इदं जातं खलु मूलकेन पचतकी इत्यादौ अतिव्याप्तेः इदम् उक्तं खलु इदं वैयाकरणानां ब्रह्मास्त्रमस्ति यत्र लक्ष्यदोषः उच्यते तत्र नैयायिकस्य समाधानं न लभ्यते कुतः लक्ष्यं तु सूत्रेणैव साधनीयम् इति किं वदति यदि भवन्तः अत्र तद्धितशब्दस्य सूत्रगततद्धितशब्दस्य तद्विशिष्टपरत्वं वदन्ति चेत् पचतकी इत्यत्र अव्ययसर्वनाम्ना मकच् प्राकृतेः इति किभागात् पूर्वम् अकच् प्रत्ययो भवति अयमपि न तद्धितान्तः अपि तु तद्धितविशिष्टः इति कृत्वा तद्धितविशिष्टत्वात् पचतकी पचति इति खलु अयं वस्तुतः पचति इति तिङन्तं तत्र अव्ययसर्वनाम्ना मकच् प्राकृतेः इत्यनेन तिङश्च तदुत्तरं सूत्रं तिङश्च इति सूत्रेण किं क्रियते अकच् प्रत्यय पचति मध्ये ति इति इकारात् प्राक् अकारः उच्यते चेत् किं जातं पचतकी इदानीं पचतकी इत्यस्यापि तद्धितान्तत्वं स्यात् पचति इत्यस्य तद्धितान्तत्वम् इष्यते वा पचति इति तद्धितान्तं वा तिङन्तं वा इदमेव खलु इदानीं त्वन्मतरीत्या यदि तद्धितशब्दस्य तद्धितान्तः इत्यर्थो नोच्यते तद्धितविशिष्टः इत्यर्थः उच्यते तर्हि पचतकी इत्यस्यापि तद्धितत्वं स्यात् सत्यां प्रातिपदिकसंज्ञा स्यात् सत्यां प्रातिपदिकसंज्ञायां विभक्त्यादि सुब्लुक् नास्ति सुब् नास्ति खलु सुबुत्पत्तिः स्यात् पचतिः पचतकिः इत्यादि प्रयोगः स्यात् तद् नेष्यते सर्वापेक्षया सौकर्यं पचति इति इत्यस्यापि तद्धितत्वं स्यात् तद्धितान्तत्वं नास्ति तद्धितविशिष्टत्वं स्यात् तद्धितविशिष्टत्वं दृश्यते तद्धितविशिष्टत्वप्रयुक्तं प्रातिपदिकत्वं स्यात् इति विशेषः यद्यपि तद्धितविशिष्टः एव सः
अवगतं खलु पचतकी इत्यादौ अतिव्या अत्र नैयायिकेन समाधानं वक्तुं न शक्यते कुतः लक्ष्यं यदस्ति तत् केवलं सूत्राधीनम् अत्र एवम् इष्टापत्तिः इति त्वया वक्तुं न शक्यते साधुत्वान्वाख्यान बलं तु शास्त्रस्यैव अस्ति अयं शब्दः साधुः अयं शब्दः न साधुः इति नैयायिकः तत्र हस्तप्रक्षेपं न करोति इति कृत्वा अन्ततो गत्वा पचतकी इत्याद्य सिद्धिरस्ति इति कृत्वा अत्र एतत् सूत्रयोजनायां नैयायिकबन्धाः नादर्तव्यः अपि तु वैयाकरणानां यः पक्षः स एव आदर्तव्यः पचतकी कस्मिन् अर्थे पचति अवी सर्वनाम्नाम् अकच्प्राक्टे खलु तत्र कुत्साद्यर्थ पचति सम्यक् पचति कुत्सितं पचति इत्याद्यर्थेषु पचतकी इति भवति तत्र कन् प्रत्ययः अश्वकः इति इवे प्रतिकृतौ इत्यारभ्य तद्धितप्रकरणे कानिचन सूत्राणि उक्तानि ते स्वार्थिकप्रत्ययाः तत्र अत्यन्तं स्वार्थिकाः न सन्ति प्रकृत्यर्थविशेषं वक्तुमेव ते अर्थः उक्तः ते कुत्सः अनुकम्पितः इति अनेके अर्थाः सन्ति तेषु अर्थेषु अन्यतमेषु अर्थेषु अकच् प्रत्ययः भवति एक एव अर्थो नास्ति अन्यतमः अनुकम्पितः सन्दर्भानुसारेण अनुकम्पितः कुत्सितः शिल्पी योग्यः अनेकेषु अर्थेषु सम्यक् पाकः यदि पचतकी इति वक्तुं शक्यते तत् प्रकरणात् ज्ञातव्यमस्ति किञ्चैवं सति किञ्चैवं कृद्ग्रहणपरिभाषया मूलकेनोपदंशम् इत्यादौ अतिव्याप्तिर्दुर्वारैव इत्यास्तान् तावत् ह्यः एवं रात्रौ ह्यः सायङ्काले अस्मिन् विषये चिन्ता जाता ह्यः यया रीत्या तस्य वारणं कृतं तद्वारण इदानीं नैयायिकरीत्या सूत्रार्थः योज्यते चेत् तद्वारणमपि न कर्तुं शक्यते पूर्वं चिन्तितं मूलकेनोपदंशम् इत्यत्र मूलकेनोपदंशम् इत्यत्रापि प्रातिपदिकसंज्ञा विशिष्टस्य प्रातिपदिकसंज्ञा प्राप्नोति विशिष्टस्य प्रातिपदिकसंज्ञा मा भूः मम कस्य प्रातिपदिकसंज्ञा अपेक्षते उपदंशम् इत्यस्यैव प्रातिपदिकसंज्ञा अपेक्षते मूलकेन इति विशिष्टस्य प्रातिपदिकसंज्ञा नेष्यते इति वक्तुं ह्यः कश्चन विचारः आगतः मूलकेनोपदंश परन्तु कर्तुं न शक्यते कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषा सहकारेण विशिष्टस्यैव कृतं तथा वर्तते तथा विशिष्टस्यैव प्राप्नोति इत्युक्तौ अत्र समासग्रहणकृतनियमेन परत्वात् बाध्यते अतः कृद्ग्रहणपरिभाषा प्रकृतसूत्रविषये न प्रवर्तते इति ह्यः व्यवस्था कृता इदं स्मर्यते खलु मया तत्र एकः विशेषः अंशः योजितः तत्र समासत्वं वाक्यत्वं च उभयं भवतु इति तद् प्रकृतमूले नास्ति तद् मया व्याख्यानान्तरं दृष्ट्वा योजितं तद् योजितं मा वा योजितं मूलमेव योजनीयं चेत् तम् अंशं त्यजतु तत्र प्रश्नः कः आसीत् मूलकेनोपदंशम् इत्यत्र उपदंशम् इति शब्दस्यैव मम किं प्रातिपदिकसंज्ञा अपेक्षते इदानीं त्वदुक्तरीत्या यत्र सङ्घाते पूर्वभागः पदमुत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि वाक्यस्य इति समासस्यैव इति नियमानुसारेण कृद्ग्रहणपरिभाषा सहकारेण विशिष्टस्य प्राप्नोति इत्युक्तौ तत्र समाधानम् उक्तम् अत्र विषये न प्रवर्तते इदानीं त्वद्रीत्या आलोच्यते चेत् कृद्ग्रहणपरिभाषया मूलकेनोपदंशम् इत्यादि कुतः तस्य अर्थवत्वमेव नास्ति मूलकेनोपदंशम् इति विशिष्ट कृद्ग्रहणपरिभाषा मया किम् उक्तम् अर्थवत्पदम् अनुवर्तते अर्थवत्पदसहकारेण अनेन सूत्रेण कृद्ग्रहणपरिभाषा पूर्वं तथैव उक्तं खलु कीदृशं समाधानम् उक्तम् समासनियमस्य परत्वात् समासग्रहणकृतनियमेन परत्वात् बाधः इति मया उक्तं यदा समासग्रहणस्य नियमत्वमस्ति तदा एव परत्वात् बाधः कर्तुं मया शक्यते इदानीं नियम एव नास्ति चेत् विध्यर्थ एव अर्थवत्पदम् अत्र समासः अर्थवान् भवति चेत् विध्यर्थता एव वक्तव्या तर्हि नियमस्य फलत्वं वक्तुं न शक्यते समासग्रहणकृतनियमेन नियमस्य अपवादत्वात् फलत्वात् इत्यस्य शब्दरत्नकारः व्याख्यानं करोति अपवादत्वात् इति तस्य प्राबल्यं वदति तदेव सः निषेधांश्च बलीयांसः इति नियमं स्वीकृत्य तत् शब्दरत्नग्रन्थः पठ्यते स्वारस्यको भवति किञ्चित् वदामि यदा यः सायङ्कालेपि केनचित् अत्र उक्तमिति मन्ये अवच्छेदकघटितं किं तद् निषेध्यतावच्छेदक उद्देश्यतावच्छेदकं इत्यादि केन उक्तं इति नास्ति तत् सम्यक् उक्तं परन्तु
तत्र एकः क्लेशः अस्ति कः तत्र द्वयं यत्र नियमसूत्रमुच्यते तत्र द्वयी गतिः विधिमुख नियमशास्त्राणां विधिमुखेन प्रवृत्तिः सामान्यशास्त्रतात्पर्यसङ्कोचकता इति एकं नियमशास्त्राणां निषेधमुखेन प्रवृत्तिः इति नियमशास्त्राणां विधिमुखेन प्रवृत्तिः इति स्वारस्यकः तदर्थम् एकम् उदाहरणं वदामि पदे जुहोति आहवनीये जुहोति इति एक शास्त्रद्वयं मीमांसायाम् आहवनीये यदा इदानीं भवन्तः इष्टिं दृष्टवन्तो वा इष्टिं तत्र अग्नित्रयं भवति गार्हपत्याग्निः दक्षिणाग्निः तृतीयम् आहवनीयम् इति खलु गार्हपत्यं दक्षिणाग्निः आहवनीयम् यत्र अयम् इष्टौ नियमः कुत्र आहुतिर्होतव्या दक्षिणाग्नौ आहुतिर्होतव्या इति चेत् विशिष्य वदन्ति इयम् आहुतिः दक्षिणाग्नौ होतव्या इति इयम् आहुतिः गार्हपत्ये होतव्या इति यत्र आहुतिर्न होतव्या आहुतिस्तु उच्यते कुत्र होतव्यम् इति नोच्यते चेत् तत् कुत्र होतव्यम् आहवनीये होतव्यम् इति सामान्यतः तेषां नियमः नाम आहुतिः कुत्र होतव्या इति नोच्यते चेत् सामान्यतः किमस्ति आहवनीये होतव्यम् इति अतः यत्र विशिष्य उच्यते कदाचित् ब्राह्मणस्य दक्षिणे हस्ते होतव्यं कदाचित् हस्ते होतव्यं भवति कदाचित् पदे होतव्यं भवति पदे होतव्यं हस्ते होतव्यम् एवं पर्णपलाशायाम् एवं बहु बहु होतव्यम् इति यत्र विशिष्य उच्यते तत्र तु तत्रैव होतव्यं यत्र स्थलं नोच्यते तत्र आहुतिमात्रम् उच्यते चेत् आहवनीयम् इत्येव परन्तु इदानीम् आहवनीये जुहोति इति सामान्यशास्त्रं पदे जुहोति इत्यादि शास्त्राणि पदे जुहोति हस्ते जुहोति इत्यादि विशेषशास्त्राणि इदानीम् एकम् आहवनीये जुहोति इत्यपि प्रमाणं पदे जुहोति इत्यपि प्रमाणम् आहवनीये जुहोति इति सामान्यशास्त्रमस्ति इति कृत्वा यत्र पदे जुहोति इत्यस्मिन् स्थलेपि पदेपि होमः आहवनीयेपि होमः इति होमः क्रियते वा न क्रियते इतोपि स्पष्टं वक्तव्यं चेत् भवतां वृद्धिरादेच् अदेङ्गुणः इति सूत्रद्वयमस्ति वृद्धिरेचि अदेङ्गुणः वृद्धिः कुत्र कुत्र भवति गुणः कुत्र कुत्र भवति गुणः कुत्र भवति कस्मिन् परे भवति अचि परे वृद्धिस्तु एचि परे अस्ति इदानीम् एच् अजस्ति वा न वा अस्ति एच् अजस्ति चेत् कृत्वा अच्त्वा तस्मिन् परे किमर्थं गुणो न क्रियते गङ्गा अपवादः कुतः अपवादः निरवकाशत्वात् इति खलु अतः तर्हि गुणशास्त्रस्य कः अर्थः तर्हि अचि इति शास्त्रं तु बाधितं नाम विशेषशास्त्रं यदा गृहीतं यद्यपि अच्पदं श्रूयते अच्पदं तु एक्षु अपि शक्तं तथापि विशेषशास्त्रं पर्यालोच्य अचिति श्रूयमाणेपि अचिति पदस्य एच् भिन्ने अचि इत्येव अर्थः वक्तव्यः खलु इको एणिचि इत्यत्रापि एवमेव अचि इदानीं हरि ईश्वर अत्र यणादेशस्य प्रसक्तिरस्ति वा न वा तत्र यणादेशः किमर्थं न क्रियते अतः अत्र किं जातं यद्यपि यत्र यत्र अस्माभिः सामान्यप्रयोगः क्रियते तत्र तदीयम् अपवादं परिशील्य अस्य संकोचः कर्तव्यः इति सर्वसम्मतमस्ति इदानीं नियमशास्त्रस्थलेपि अर्थवदधातुरप्रत्ययः प्रातिपदिकं कृत्तथितसमासाश्च इति सूत्रद्वयमस्ति इदानीं भवता किमुच्यते समासस्थलेपि प्रथमसूत्रेणैव सिद्धम् इति उच्यते तर्हि प्रथमसूत्रेण समासग्रहणं नियमार्थम् इति नियमार्थं स्वीकृत्य व्यावृत्तिः क्रियते इयं व्यावृत्तिनामकः पदार्थः इत्युक्तौ पूर्वसूत्रे अर्थवच्छब्दस्वरूपे समासातिरिक्ते संकोचः कर्तव्यः इत्यर्थः समासातिरिक्त नियमः कीदृशम् अर्थं बोधयति इत्युक्तौ पूर्वसूत्रार्थः यदा आलोच्यते तद् धातुभिन्न प्रत्ययभिन्न प्रत्ययान्तभिन्न अर्थवच्छब्दस्वरूपं यद्वर्तते तत् समासभिन्नं च भवेत् समासस्य तु अस्ये समास इदानीं नियमशास्त्रस्य विधिमुखेन प्रवृत्तिः समासस्य केन सूत्रेण प्रातिपदिकसंज्ञा द्वितीयसूत्रेण वा कृत्तथितसमासाश्च इत्यनेनैव प्रातिपदिकसंज्ञा
वाक्यस्य वारणं जातं कुतः आलोचना पूर्वं विचारमात्रेण पूर्वसूत्रेणैव सिद्ध्यति खलु इत्यादिकम् आलोचना या कृता तेन तु वाक्यस्य व्यावृत्तिर्जाता यदा समासस्य प्रातिसंज्ञा कर्तव्या तत् पूर्वसूत्रेण अस्माभिः एतावत्पर्यन्तं किम् आलोच्यते पूर्वसूत्रेणैव सिद्धे अत्र सूत्रे नियमार्थम् परन्तु यद्यपि सिद्धिः कर्तव्यं तु केन सूत्रेण इत्युक्तौ द्वितीयसूत्रेण एव कर्तव्यं कुतः विधिमुखेन प्रवृत्तिः नियमशास्त्राणां सर्वेषां विधिमुखेन प्रवृत्तिः तर्हि नियमः यदि विधिमुखेन प्रवृत्तिः चेत् नियमः कथम् इत्युक्तौ किं करोति इत्युक्तौ पूर्वशास्त्रे सङ्कोचं जनयति नाम एतदतिरिक्तविषयकतया तद्धितसमासातिरिक्तविषये एव तत् सूत्रं प्रवर्तते इति सङ्कोचं जनयति एतत् सूत्राभावे एतादृश पुनर्ग्रहणाभावे तादृशसङ्कोचे हेतुर्नास्ति इति इदं विधिमुखेन प्रवृत्तिः परन्तु ग्रन्थः प्रकृतग्रन्थः मनोरमाग्रन्थः एवं रीत्या न प्रवृत्तः अयं तु निषेधाश्च बलीयांसः दीक्षितस्य मनोरमाकारस्य एवमभिप्रायः नियमशास्त्राणां विधिमुखेन प्रवृत्तिः सामान्यशास्त्रतात्पर्यसङ्कोचकता नियमशास्त्राणां निषेधमुखेन प्रवृत्तिः निषेधांश्च बलीयांसः इति पक्षद्वयमपि यथासौकर्यं व्यवस्थापनीयम् इति शब्दरत्नकारः अत्र विरोधं करोति अत्र पक्षद्वयं नास्ति कुतः केनापि मया आरम्भे मीमांसा दृष्टान्तः खलु यैः नियमः इति व्यवहारः क्रियते तैः सर्वैरपि विधिमुखेनैव तत्र व्यवहारः क्रियते निषेधमुखेन व्यवहारः इति तु ते न कुर्वन्ति इति कृत्वा केवलम् आर्थिकम् अंशम् इदानीं राज्ञः प्रथमभार्या योग्या इत्युक्तौ द्वितीयादिभार्याणाम् अयोग्यत्वं यथा अवगम्यते तत् शाब्दं नास्ति शब्दस्य अर्थो नास्ति किञ्च प्रकरणात् यद् शब्दैकगम्ये अर्थे व्याकरणादिशास्त्रेषु एतादृशन्यायाः कार्यं न कुर्वन्ति कुत्र राज्ञः प्रथमभार्या योग्या इत्युक्तौ द्वितीयभार्यायाः अयोग्यत्वं न अभिव्यज्यते कुतः द्वितीयभार्या अयोग्या इति कथं ज्ञायते यत्र प्रत्यक्षादिप्रमाणानि यत्किमपि वस्तु प्रमाणसिद्धं भवेत् प्रमाणेनैव ज्ञातः अर्थः अस्माभिः विषयीकर्तव्यः यत्र शब्दप्रमाणापेक्षया इतरप्रमाणान्यपि कार्यं कुर्वन्ति तादृशस्थले राज्ञः प्रथमभार्या योग्या इत्युक्तौ द्वितीयादिभार्याणाम् अयोग्यता प्रमाणान्तरेण गृह्यते केवलम् अर्थापत्ति एतादृशं प्रमाणान्तरमस्ति यस्मिन् वस्तुनि साधुत्वाख्ये वस्तुनि शब्द एव एकं प्रमाणं तत्र एतादृशन्यायाः कार्यं न कुर्वन्ति इति स्थितिः अतः शब्दः यथा वदति भाष्यकाराः अपि किं वदन्ति शब्दप्रमाणका वयं यत् शब्द आह तदस्माकं प्रमाणं शब्दः अस्ति इत्युक्तौ अस्ति शब्दः अस्ति इति वदति चेत् तत्र नास्ति इति प्रमाणं विना न वक्तव्यं प्रमाणं वक्तव्यम् इति अतः तत्र शब्दरत्नकारः इमम् अंशं भेदं स्वीकृत्य मनोरमाकारस्तु किञ्चित् अत्र निषेधमुखेन प्रवृत्तिं स्वीकृत्य निषेधांश्च बलीयांसः इत्यभिप्रायेण योजयति तादृशी योजना न समीचीना इत्यभिप्रायं वक्तुमेव अयं शब्दरत्नग्रन्थे अत्र सर्वोपि विचारः प्रवर्तते अत्र सिद्धान्ते इदं जातं खलु इदानीं मूलके नोपदम् इदं मया किमर्थम् उक्तं मूलके नोपदंशम् इत्यत्र उक्तम् अनयोः विरोधः तत्र अस्ति यः अंशः योजितः तत्रैव अंशं योजयितुम् इमम् अंशम् उक्तवान् किञ्चैवं सति कृद्ग्रहणपरिभाषया मूलके नोपदंशम् इत्यादौ अतिव्याप्तिः दुर्वारैव कुतः त्वन्मते नियमस्य समासग्रहणस्य नियमार्थता वक्तुं न शक्यते विध्यर्थता एव वक्तव्या विध्यर्थतायां सत्यां तस्य प्राबल्यं वक्तुं न शक्यते तस्य प्राबल्यं कथं वक्तव्यं प्राबल्यं कथं निषेधांश्च बलीयांसः दीक्षितः किं चिन्तयति निषेधमुखेन अयं ग्रन्थः प्रवृत्तः निषेधश्चेत् अयं निषेधांश्च बलीयांसः कश्चित् निषेधांश्च बलीयांसः इति लोकेपि अस्ति पठा इत्युक्तौ पठामि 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 इति वदति परन्तु चेत् धूर्तः छात्रः न पठामि इति वदति चेत् तस्य किमपि कर्तुं न शक्यते अयं किमपि प्रार्थयतु किमपि करोतु किमपि ददातु सः न निषेधं करोति अहं न पठामि इति तस्य चेत् प्रतिज्ञा वर्तते तस्य निषेधस्य पुरतः
अस्य गुरोः यावान् वाग्व्यापारो भवतु सः वाग्व्यापारः सर्वोऽपि निरर्थः भविष्यति इति कृत्वा निषेधस्य तन्मनसि तादृश निषेधबुद्धिर्नागच्छेत् यथा अहं न पठामि इति तस्य निश्चयो जातश्चेत् किमपि कर्तुं न शक्यते अतः निषेधांश्च बलीयांसः अयं नास्ति विशेषः पश्यतु अहं पठामि इति निश्चयं करोति कश्चिदागत्य पठित्वा किं करोषि इति उच्यते झटितिबुद्धौ गच्छति अयं विशेषः अतः विधेः बलवत्तं नास्ति निषेधस्य बलत्वं स्वाभाविकमस्ति मा कुरु न करोमि इत्युक्तौ झटिति गच्छति शब्द लोकप्रभावः बुद्धिस्वभावः अतः निषेधांश्च बलीयांसः इति कृत्वा निषेधमुखेन उच्यते चेत् तस्य बलवत्वं वक्तव्यं बलवत्वे अतएव तस्य प्रबलम् इदानीं तादृशं बलं वक्तुं न शक्यते इति वदति दीक्षितरीत्या खलु वक्तव्यं निषेधमुखेन वदति निषेधश्चेत् समासग्रहणं बलवान् भविष्यति तादृशं बलवत्वम् इदानीं वक्तुं न शक्यते कुतः विधिरेव नियमो नास्ति अतः मूलकेनोपदंशम् इत्यत्र यः परिहारः मया कृतः सः असङ्गतः स्यात् इति नैयायिकरीत्या योजनायां क्लेशो वर्तते चकारः अनुक्तसमुच्चयार्थः तेन निपातस्य अनर्थकस्य प्रातिपदिकसंज्ञा वक्तव्या इति कथार्थं वार्तिककाराः च इत्यादि वाक्यालङ्कारेषु ये चकारादयः प्रयुज्यन्ते तेषाम् अर्थः प्रसिद्धः द्योत्योऽपि अर्थो नास्ति केषाञ्चित् तत्र चार्थे द्वन्द्वः इत्यत्र चकारस्य चत्वारः अर्थाः उक्ताः खलु इतरेतरयोगद्वन्द्वः समाहारः अन्वाचयः समुच्चयः इदानीम् अयं यद्यपि अयं चत्वारोऽपि अर्थाः चकारस्य वाच्याः अर्थाः न सन्ति द्योत्याः अर्थाः परन्तु चकारस्य किञ्चित् कृत्यमस्ति किञ्चित् परन्तु वाक्यालङ्कारेषु ये चकाराः प्रयुज्यन्ते चकारादयः च वाः इत्यादयः तेषां द्योत्योऽपि अर्थो नास्ति अतः सुतरामर्थवत्वं नास्ति इति कृत्वा पूर्वसूत्रद्वयेन यदा अर्थवत्सूत्रेण कृतसिसमासूत्रेण च सूत्रद्वयेनापि अत्र प्रातिपदिकसंज्ञायाम् अप्राप्तायां वार्तिककारेण आरब्धं निपातस्य अनर्थकस्य प्रातिपदिकसंज्ञा वक्तव्या इति नूतनम् एकं वार्तिकम् आरब्धं तद्वार्तिकं नारम्भणीयं कुतः सूत्रकार एव तद्विषये व्यवस्थां करोति किं च इति वदति कृत्तवर्णेनाप्यनर्थकेन न भवितव्यं सूत्रं खलु अल्पाक्षरमसन्दिग्धं सारवद्विश्वतो मुखं सूत्राणाम् इदम् अलङ्कारः अल्पैः सामान्यतः अल्पैः अक्षरैः उच्यते चेत् बोधो न भवति परन्तु सूत्राणाम् अयं विशेषः अल्पैरेव अक्षरैः वक्तव्यं तथा च इति केवलं सूत्रे अलङ्कारार्थं चकारशब्दः न प्रयोक्तव्यः इति कृत्वा सूत्रे विद्यमानस्य च शब्दस्यापि किञ्चित् कृत्यं वक्तव्यं तत् किं निपातस्यापि अनर्थकस्य प्रातिपदिकसंज्ञा यथा स्यात् इत्येतदर्थमेव सूत्रकारः अत्र च शब्दं करोति वार्तिकमपि व्यर्थं नास्ति यदि वार्तिकं न स्यात् तर्हि एतादृशः अर्थः स्वीकर्तव्यः इत्यपि न ज्ञायते खलु तादृशवार्तिकसत्त्वे तादृशः वार्तिकार्थः अत्र लब्धः इति तु पूर्वोक्तं खलु कस्यापि मतस्य खण्डने तात्पर्यं नास्ति वार्तिकारः एव अंशं न ब्रूयात् चेत् च शब्देन अयमर्थः ग्राह्यः सुलभं ग्राह्यः इति अस्माकं कथं ज्ञायते चकारः अनुक्तसमुच्चयार्थः तेन निपातस्य अनर्थकस्य प्रातिपदिकसंज्ञा वक्तव्या इति गतार्थं येषां द्योत्योऽपि अर्थो नास्ति तदर्थमिदम् अवद्यति अनुकरणेषु तु अनुकार्येण सह अभेदविवक्षायाम् अर्थवत्वाभावादेव न प्रातिपदिकत्वं भूसत्तायाम् इति यथा भेदविवक्षायां तु संज्ञा स्यादेव भुवो बुक् इति यथा इदमुक्त्वा स्थापयामः इदानीम् एकं नूतनम् अंशं वदति अनुकरण अनुकार्ययोः भेदविवक्षा अभेदविवक्षा इति भवति अनुकरण अनुकार्ययोः अभेदविवक्षा यदा भवति विवक्षा नाम मम इच्छाधीनं कर्तुं शक्यते अनुकरण अनुकार्ययोः यदा अभेदविवक्षा तदा अर्थवत्वं नास्ति यदा भेदविवक्षा तदा अर्थवत्वं वर्तते इति अनेन किं सूचयितुमिच्छति ग्रन्थकारः इत्युक्तौ यदा अर्थवत्वमस्ति तदा प्रातिपदिकसंज्ञा यदा अर्थवत्वं नास्ति तदा संज्ञा नास्ति तत्र उभयथापि प्रयोगो वर्तते इदानीं लक्ष्यं दृष्ट्वा आलोचयामश्चेत् सौकर्यं भवति भूसत्तायाम् इत्यपि प्रयोगः क्रियते भुवो वुग्लुङ्लिटोः इति भुवः इत्यपि प्रयोगः क्रियते उभयत्रापि भूधातुरित्येव अर्थः खलु भुवो वुग्लुङ्लिटोः इत्यत्र भुवः इति विभक्त्यन्तपदप्रयोगः क्रियते तस्य को अर्थः भूसत्तायाम् इत्यत्र भूधातुप्रयोगः तस्य कः अर्थः भूधातुरित्यर्थः
एक एव अर्थः कदाचित् एक एव शब्दः कदाचित् सविभक्तिकप्रयोगः कृतः कदाचित् निर्विभक्तिकः प्रयोगः कृतः इदं सङ्गतं न भवति खलु इदम् अस्य उपादनं कथं कर्तव्यम् अन्यतरत् साधु इति वक्तव्यम् अन्यथा उभयं साधु इति वक्तव्यम् इदानीं किं चिन्तयति उभयं साधु कुतः कदाचित् भूसत्तायाम् इत्यत्र प्रातिपदिकसंज्ञा नास्ति प्रातिपदिकसंज्ञा नास्ति इति कृत्वा तत्र प्रातिपदिकसंज्ञा नास्ति चेत् सुबुत्पत्तिर्नास्ति इति परन्तु भूसत्तायाम् इत्यस्य प्रातिपदिकसंज्ञा कुतो नास्ति अर्थवत्त्वं नास्ति इति वक्तव्यम् अर्थवत्त्वं नास्ति चेत् पूर्वोक्तरीत्या भूसत्तायाम् इत्यत्र स एव अर्थः प्रतीयते भुवो वल्क्लुङ् इत्यत्र स एव अर्थः प्रतीयते खलु अर्थे यदि अर्थो न स्यात् यदा च इत्युक्तौ यः द्योत्योऽपि अर्थो न भाति तद्वत् भूसत्तायाम् इत्युक्तौ अर्थः न प्रतीयात् परन्तु भूसत्तायाम् इत्युक्तौ भूधातुः इति अर्थः प्रतीयते भुवो यत्र सविभक्तिकप्रयोगे अर्थवत्वे यादृशः अर्थः प्रतीयते तादृश एव खलु अर्थः प्रतीयते तर्हि अर्थो नास्ति इति कथम् इत्युक्तौ तदर्थमुच्यते भेदविवक्षा अभेदविवक्षा इति अभेदविवक्षा इत्यस्य कः अर्थः अनुकरणस्य कः अर्थः यदा अनुकरणं क्रियते अनुकरणस्य कः अर्थः भवितुमर्हति अनुकार्यम् अर्थः कस्यचित् अहम् इमिटेट् करोमि इमिटेट् करणस्य कः अर्थः सः एवम् उक्तवान् इत्येव खलु सः एवं वदति अर्थेन सह सम्बन्धो नास्ति शब्दस्य अनुकरणशब्दस्य अनुकार्यशब्देन एव सम्बन्धः अनुकार्यस्य शब्दस्य यो अर्थः तेन सह सम्बन्धः अनुकरणस्य शब्दस्य नास्ति इति खलु इदानीम् इदम् अयम् अनुकरणः शब्दः अनुकार्यीभूतः यः शब्दः तं कथम् उपस्थापयति इत्युक्तौ सादृश्यात् उपस्थापयति इति वदन्ति न तु वृत्त्यात् खलु तत्र यया आनुपूर्व्या सः गवित्ययमाः बालः बाले अस्माभिः गृहे तद् बहु अनुभूयते बालकाः यदा बहु मधुरं भाषन्ते अल्पं भाषन्ते एतेपि तथा भाषणम् आरभन्ते सः शब्दः अपशब्दः इति जानन्तः अपि एवमेव खलु गृहे यस्य गृहे बालिकाः भवन्ति बालाः बालिकाः भवन्ति ते अर्धमर्धं विचित्रं वदन्ति तद् एते अनुवदन्ति तस्य अयं शब्दः साधुशब्दो नास्ति इति अयं न जानाति वा जानाति जानन्नपि शब्दं तस्य तदीयं शब्दम् अनुकरोति तदीयं शब्दमात्रम् अनुकरोति खलु इदानीम् अनुकरणे अस्य कोऽभिप्रायः तादृशशब्दमात्रम् अनुकर्तव्यम् अयं शब्दः साधुर्नास्ति चेदपि अयमेवम् अवोचत् अयं बालकः एवं वदति इति खलु अयम् अनुवादं करोति अस्य अनुकरणशब्दस्य अनुकार्यमेव अर्थः परन्तु अनुकार्यमपि वृत्त्या न उपस्थापितम् प्रातिपदिकसूत्रे भवता वृत्त्यार्थबोधकत्वम् अर्थवत्वम् अपेक्षते इदं तु सादृश्यात् उपस्थितम् अयम् अनुकरणशब्दात् अनुकार्यरूपं यत् शब्दस्वरूपं तद् केन रूपेण उपस्थितं राम इति रामः इति मूले अस्ति भोः तस्य सः अयं रामः इत्यवोचत् झटिति अयं राम इति वदति इति मया अनूदितम् इदानीं राम इति वदतः अत्र रामशब्दस्य को अर्थः अनेन उक्तः रामशब्द एव अर्थः खलु अत्र तस्य तदुक्ते शब्देन सह सादृश्यं वर्तते इति कृत्वा सादृश्यादयं शब्दः उपस्थितः न तु वृत्त्या शक्ति वा लक्षणा वा तत्र नास्ति इति कृत्वा यत्र शक्त्या उपस्थितिर्न भवति अपि तु सादृश्यवशात् अनुकरणेन अनुकार्यस्य शब्दस्वरूपस्य उपस्थितिः तत्र अभेदविवक्षा इत्युच्यते अभेदविवक्षा नाम अतएव इदं मया किमर्थमुच्यते भवतां तु बोधस्तु उभयं समानः भू सत्तायाम् इत्यत्रापि स एव अर्थः प्रतीयते भुवो वग्लुण्मिटो इति भूधातुरित्येव प्रतीयते परन्तु कः विशेषः इत्युक्तौ परन्तु वैचित्र्यं किमर्थम् एकत्र विभक्तिः क्रियते एकत्र विभक्तिः न क्रियते इत्यत्र मम अर्थे विवक्षा अस्ति नाम अयम् अर्थस्तु उभयत्र भूधातुरित्येव परन्तु अर्थस्य उपस्थितौ वैलक्षण्यमस्ति तत्कारणे सादृश्यवशात् अयमर्थः उपस्थितः इति एकत्र वृत्त्या अर्थः उपस्थितः इति एकत्र यदा वृत्त्या अर्थः उपस्थितः इति यदा अहं कल्पयामि तदा अर्थवत्वमस्ति वृत्त्यार्थबोधकत्वमेव अर्थवत्वम् इति कृत्वा
यदा तादृश अर्थः अस्ति चेत् किं भवति तत्र प्रातिपदिकसंज्ञा भवति सत्यां प्रातिपदिकसंज्ञायां विभक्त्यादयः उत्पद्यन्ते वृत्त्या अयमर्थः नोपतिष्ठते अपि तु सादृश्यादेव खलु गवित्ययमाः इति अपशब्दप्रयोगः मया बालिका उदाहरणं तदर्थमेव दत्तं मया अस्माभिः ज्ञात्वापि अपशब्दप्रयोगः कदा क्रियते अन्यः एवम् अवोचत् इति वक्तुमेव तस्य अनुकरणं क्रियते अनुकरणे सर्वे शब्दाः साधवः पुनः गो इति शब्दः अस्ति वस्तुतः अस्माभिः गौः इत्येव प्रयोक्तव्यं कदाचित् गो इति प्रयोगं कृतवान् अयम् अपशब्दः तदा झटिति वदति अयं गौः इति वक्तव्ये गो इत्ययमाः इति प्रयोगं करोति इदानीं गो इत्ययमाः इति यदा तद् सन्धिः क्रियते चेत् गवित्ययमाः यदा गवित्ययमाः इत्याह अयं गो इति शब्दः साधुर्वा असाधुर्वा साधुः साधुः कुतः मया गौः इति अर्थं चतुष्पाद व्यक्तिः शास्नालाङ्गुलादिमत् व्यक्तिं बोधयितुम् अयं शब्दः न प्रयुक्तः अनेन गो इति शब्दः प्रयुक्तः इति मया शब्दः प्रयुक्तः खलु तदा अयं शब्दः साधुरेव तत्र अयं शब्दः कस्मिन् अर्थे असाधुः शास्नालाङ्गुलादिमत् व्यक्तौ असाधुः अनुकरणे अयं साधुरेव अतः अनुकरणे सर्वे शब्दाः साधवः एव असाधु शब्द एव नास्ति खलु अतः तत्र मया विवक्षा क्रियते तर्हि द्वयी गतिरस्ति कदाचित् विभक्तिप्रयोग सविभक्तिकप्रयोगः कदाचित् निर्विभक्तिकप्रयोगः तदा व्यवस्था कर्तव्या तदा ग्रन्थकारेण व्यवस्था क्रियते भेदविवक्षा अभेदविवक्षा भेदविवक्षा नाम का यत्र मया वृत्त्यार्थबोधकत्वं कल्प्यते यद्यपि शब्दस्वरूपमेव अर्थः अनेन शब्देन गो इति शब्देन गो इत्यानुपूर्वी इति यः अर्थः सः वृत्त्या उपस्थापितः इति झटिति वक्तव्यं वृत्त्या नाम शक्तिः लक्षणा वा शब्दस्य अर्थे खलु शक्तिर्भवति शब्दस्य शब्दे शक्तिर्भवति वा इत्युक्तौ अस्माकं मते अस्ति शब्दोऽपि शाब्दे भासते इति स्वयं स्वीकुर्मः शब्दोऽपि शाब्दे भासते यद्यपि सर्वेषु अर्थेषु पञ्चकं भान्ति इति नाम यः शब्दः उच्चार्यते तत्र पञ्च अर्थाः नियतं भान्ति के अर्थाः स्वार्थ द्रव्य लिंग संख्या कारकम् इदम् अवश्यं भान्ति एतेषाम् अभावं विना तद् द्रव्यमेव न भवति अन्यथा क्रिया भवति द्रव्यम् इत्युक्तौ तत् किं भवति स्वार्थ द्रव्य इदं द्रव्यमिति आश्रयः इदं द्रव्यमिति पारिभाषिकम् यद् वस्तु प्रतिपादनीयम् एते पञ्चपदार्थाः अवश्यं भायात् खलु एतेषां भानं विना वस्तुनः भानमेव नास्ति तद्वदत्र इदानीं यदा एते पदार्थाः न भान्ति इति स्थलमेव नास्ति न इदं किमर्थम् आरब्धम् इदानीं पञ्चपदार्थानां भानम् अपेक्षते अनुकरणस्थले तु अनुकरणस्थले भवता किम् उच्यते एते पञ्च अर्थान् बोधयितुम् अनुकरणस्थले एते पञ्चापि अर्थाः न सन्ति खलु शब्दमात्रं बोधयितुं तदा वदति एवं मा चिन्तयन्तु यदा अर्थं बोधयितुं यथा पञ्चपदार्थः अपेक्षते तत्र अन्ततो गत्वा इदं गो इति शब्दोऽपि अर्थे नैयायिकः प्रथमं नैयायिकपक्षं स्वीक्रियते चेत् भवतां वैयाकरणपक्षः इतोपि अवगम्यते गो इति शब्दः यः अस्ति एतादृशान् पञ्च अर्थान् उपस्थापयित्वा निवृत्तो भविष्यति इतः परं तस्य व्यापारो नास्ति इदं किं करोति वाच्मेन् वत् सः इदं प्रकोष्ठं दर्शयति दर्शनानन्तरं तस्य अन्तःप्रवेशो नास्ति इति चिन्तितं कस्यचित् पुरुषस्य सः प्रवेशयित्वा गच्छति तद्वत् शब्दोऽपि किं करोति पञ्च अर्थान् उपस्थापयित्वा गच्छति ततः परं तस्य कार्यं नास्ति परन्तु तथा एतादृशस्थले वैयाकरणाः किं वदन्ति भवती अनुभवमेव परीक्षणं कुर्वन्तु गो इति शब्दः यदा उच्चार्यते सः शब्दः अर्थम् उपस्थापयित्वा निवृत्तो वा अर्थेपि सः सम्बद्धो वा इति किञ्चित् परीक्षणीयम् केन अर्थेन सम्बद्धः एव अस्ति इति भाति कुतः तत्र कारणद्वयम् अस्माकं पक्षे शब्दस्य अर्थस्य च तादात्म्यसम्बन्धः शब्दः वागर्थाविव सम्पृक्तौ वागर्थप्रतिपदि तदेव तेनापि इदमेव प्रतिपादितं वागर्थाविव सम्पृक्तौ नाम भेदः वक्तुं न शक्यते इत्यर्थः तयोः भेदः वक्तुं न शक्यते न भेदः अस्ति परन्तु भिन्नत्वेन द्रष्टुं न शक्यते इत्यर्थः तद्वत्
शब्दार्थयोः यदा तादात्म्यमस्ति शब्दः भाति अर्थो न भाति इति वा अर्थे अर्थः अस्ति शब्दः नास्ति इति मया वक्तुमेव न शक्यते इति कृत्वा तत्र शब्दोऽपि अनुस्यूततया भाति गो शब्दो नाम कः गकार अकार ओकारादयः इदम् अर्थेऽपि अस्ति इति वक्तव्यम् अर्थे अर्थे भो सास्नालाङ्गुलादिरेव अस्ति अक्षराः तत्र कथं सन्ति इति ओ व्यक्तौ अस्ति नास्ति इति मया नोच्यते व्यक्तिभानकाले शाब्दबोधो नाम कः व्यक्तिभानकालः न तु वस्तुसत्ता खलु व्यक्तिः यदा वस्तु यदा बुध्यते तद् भानकाले ये पदार्थाः भान्ति ते सर्वे शक्याः एव एते पञ्चपदार्थाः शक्याः इति किमर्थं स्वीकृतं गो इति शब्दे उच्चारिते वक्ता उच्चारयति श्रोता शृणोति श्रोतुः श्रवणकाले यदा इदं वाक्यम् आगच्छति एते पञ्चपदार्थाः झटिति युगपद् आगच्छन्ति यथा तथा शब्दोऽपि आगच्छति अत्र शब्दो नास्ति इति नाय शब्दः आगतः निवृत्तः इति प्रतीतिर्नास्ति इदानीम् एका व्यक्तिरागता माम् अन्तः त्यक्त्वा गतः इति प्रतीतिरस्ति प्रतीत्या खलु बुद्ध्या खलु वक्तव्यं तादृशभानमस्ति दृष्टान्तमात्रेण वस्तु न सिद्ध्यति तद्वदत्र शब्दः यः भाति अर्थभानकाले शब्दः न भाति इति वक्तुं शक्यते वा न वक्तुं शक्यते गौः इति शब्दोच्चारणकाले तस्मात् शब्दोच्चारणानन्तरं यः बोधः भवति तद्बोधकालेऽपि तादृश आनुपूर्वी स्मर्यते एव इति कृत्वा आनुपूर्वी अपि बोधस्य विषयो भवति इति स्वीकुर्वन्ति तद्रीत्या अत्र अनुकरणमपि अनुकार्यस्य शक्ति अनुकरणशब्दस्य अनुकार्ये शक्तिः भवितुमर्हति शब्दस्वरूपे अर्थे शक्तिः भवितुमर्हति इति यदा उच्यते तदा भेदविवक्षां कृत्वा वृत्त्यार्थबोधकत्वं स्वीकर्तव्यं तदा प्रातिपदिकादीनि सर्वाणि उत्पद्यन्ते प्रातिपदिकादिसंज्ञाः उत्पद्यन्ते इदानीं विवक्षा इति एकमेव उच्यताम् इत्युक्तौ तन्न प्रयुक्तानामिदं व्याख्यानं लोके द्विधा प्रयोगः अस्ति भूसन्तायाम् इत्यपि प्रयोगः अस्ति भुवो उद्लुङ्निटो इति प्रयोगः अस्ति उभयस्यापि साधुत्वं मया वक्तव्यम् इति कृत्वा साधुत्वं भेदविवक्षा अभेदविवक्षा च इति व्यवस्थाप्यते इति स्थितिरस्ति अवगतं खलु अनुकरणे तु अनुकार्येण सह अभेदविवक्षायाम् अर्थवत्वाभावादेव भेदविवक्षा इत्यत्रैव तात्पर्यं न भेदविवक्षा इत्यत्र वृत्त्यार्थबोधकत्वं सादृश्यादर्थबोधकत्वम् इत्यत्र यदा सादृश्यादर्थबोधकत्वं मया अर्थवत्वं सूत्र अर्थवत् सूत्रे अभिमत अर्थवत्वं नास्ति इत्यर्थः अत्र किं वदति अभेदविवक्षायाम् अर्थवत्वाभावेन इति अर्थस्तु अस्ति उत अर्थो नास्ति चेत् मया पदुक्तरीत्या उभयत्र समानार्थप्रतीतिर्न सूत्रे अभिमत अर्थवत्वं नास्ति सूत्रे वृत्त्यार्थबोधकत्वरूपम् अर्थवत्वम् अभिमतं तन्नास्ति इति कृत्वा अभेदविवक्षायाम् अर्थो नास्ति इत्युच्यते इति कृत्वा तत्र प्रातिपदिकसंज्ञा न क्रियते सादृश्यादर्थबोधकत्वम् अस्ति इति कृत्वा बोधो जायते इदानीम् एकः प्रश्नः अवतिष्ठते शाब्दबोधे वृत्त्या नैयायिकोऽपि न अङ्गीकरोति वृत्त्या अनुपस्थितस्य शाब्दबोधे न भानम् इति नियमः वृत्त्या अनुपस्थितस्यापि शाब्दबोधे भानं स्वीक्रियते चेत् घटपदोच्चारणे आकाशस्यापि भानं स्यात् इति ते आपादयन्ति वृत्त्या घटः घटशब्दस्य कम्बुग्रीवादिवत् व्यक्तौ शक्तिः इति कृत्वा बोधोऽपि तद्विषयके एव भवति वृत्त्या अनुपस्थापितस्य अपि अर्थस्य भानं स्वीक्रियते चेत् आकाशः शब्दः कुत्र तिष्ठति आकाशे तिष्ठति इति कृत्वा आकाशम् आश्रयमन्तरा आश्रयी न भाति इति कृत्वा धर्मः धर्मिणमन्तरा न भाति इति कृत्वा आकाशोऽपि तत्र भायात् आकाशस्यापि शाब्दविषय आकाशः शब्देन श्रावणप्रत्यक्षविषयः स्यात् इदं तु बहु अनिष्टम् इति कृत्वा वृत्त्या उपस्थापितस्यैव बोधः इष्टः इति नैयायिकानां काचित् व्यवस्था सा व्यवस्था भवता भञ्जिता वृत्त्या अनुपस्थितस्यापि सादृश्येन उपस्थितस्यापि बोधः अङ्गीकृतः इत्युक्तौ अत्र तु इयं तु न्यूनता अस्त्येव तन्न्यूनतां परिहर्तुं कार्यकारणभाव शब्दरत्नस्य विषयः मया केचन अंशाः इदानीं मूलेन सह पठ्यन्ते चेदेव स्वारस्यकं भवति तावन्मात्रं बोधितं सम्पूर्णं मूलं वक्तव्यं पुनः शब्दरत्नं पठनीयं चेत् सः अत्र किं वदति सत्यं वृत्त्या अनुपस्थितस्य अर्थस्य शाब्दबोधे भानं ममापि न सम्मतं
परन्तु अनुकरणस्थले केवलं मया विशिष्टः कार्यकारणभावः अतिरिक्तः एकः स्वीक्रियते। कुतः किं प्रमाणम् इत्युक्तौ गौरवम् इति न चिन्तनीयं। सूत्रकारेण द्विधा प्रयोगः क्रियते। कदाचित् विभक्ष्यो दीर्घात् इति इत्यपि प्रयोगः क्रियते, भूसत्तायाम् इत्यपि ते एव व्यवहरन्ति इति कृत्वा प्रामाणिकानाम् अस्माकम् आचार्याणां तथा व्यवहारो वर्तते इति कृत्वा केवलम् अनुकरणस्थले शब्दसामान्ये मया तथा नोच्यते, अनुकरणस्थले सादृश्यादुपस्थितस्यापि शाब्दबोधे भानं मया अङ्गीक्रियते। मया नाम वैयाकरणेन अङ्गीक्रियते। अत्र अतिरिक्तः एकः कार्यकारणभावः इतरविलक्षणः स्वीकर्तव्यः इति अत्र व्यवस्थापयन्ति। अतः अनुकरणस्थले केवलं सादृश्यादुपस्थितस्यापि वृत्त्या अनुपस्थितस्यापि सादृश्यादुपस्थितस्य शाब्दबोधे भानम् अङ्गीक्रियते इति अत्रत्यः ग्रन्थे विशेषः। तत्र भूसत्तायाम् इत्यत्र पाणिनिना एव उक्तं वा भूसत्तायाम् इति? प्रामाणिकप्रयोगः अस्ति खलु। भूसत्तायां भूसत्तायां अवश्यं पाणिनिना उक्तं। भू इत्युक्तं खलु। भू इति उक्तं। सत्तायाम् इति नोक्तं स्यात्। भू इति धातुपाठे एव खलु। भू इति मया तदर्थमेव भू इत्यस्मात् कः भवतां कः अर्थः बुध्यते? धातुरित्येव बुध्यते। भुवः इत्युक्तौ धातुरेव बुध्यते। एक एव अर्थः बुध्यते चेत् प्रयोगे वैलक्षण्यं किमर्थम् इत्युक्तौ प्रयोगविवक्षाभेदेन वृत्त्या अर्थबोधकत्वं सादृश्य। अत एव अर्थो नास्ति इति न। विचित्रं स्थलमागतम्। अस्माकम् अर्थबोधः अपेक्षते। प्रातिपदिकसूत्रे अभिमत अर्थवत्वं नास्ति इति च वक्तव्यं। प्रातिपदिकसूत्रे अभिमत अर्थवत्वं च वृत्त्यार्थबोधकत्वं। वृत्त्यार्थबोधकत्वं नास्ति, सादृश्यादर्थबोधकत्वं। सादृश्यादर्थबोधकस्य शाब्दबोधे भानं कथं? वृत्त्यानुपस्थितस्यापि अर्थस्य शाब्दबोधे भानम् अङ्गीकृतं भोः। इदं वृत्त्यानुपस्थितस्य शाब्दबोधस्य अर्थस्य भानं नैयायिकेन केनापि नाङ्गीक्रियते। केनापि तान्त्रिकेण नाङ्गीक्रियते। परन्तु अस्माकं मते अनुकरणस्थले कल्प्यते। तद् एकः विशिष्टः कार्यकारणभावः नूतनः एकः अतिरिक्तः स्वीक्रियते। अहम् अद्यतन शब्दः तद् मम अपेक्षा नास्ति खलु। सादृश्यादुपस्थितस्य न समीचीनः प्रश्नः। यदा अनुकरणवृत्त्या खलु यदा सादृश्य भेदः भासते, भेदविवक्षायां तु शब्दः भासते। किमर्थं? भेदविवक्षायां तु शब्दः वृत्त्या उपस्थितः। भवतां भेदविवक्षा नाम का उक्ता मया? भेदविवक्षायां प्रातिपदिकसंज्ञा भवति इति वक्तव्यं। प्रातिपदिकसंज्ञा केन सूत्रेण कर्तव्या? अर्थवदधातुरप्रत्ययः प्रातिपदिकम्। अर्थवदधातुरप्रत्ययः प्रातिपदिकं सूत्रेण प्रातिपदिकसंज्ञा कर्तव्या चेत् वृत्त्यार्थबोधकत्वम् अपेक्षते। वृत्त्या अनुकरण अनुकार्ययोः वृत्त्यार्थबोधकत्वं कथं? शाब्दबोधे शब्दः भाति चेदेव खलु। तन्मते सादृश्याद् यत्र अर्थस्य उपस्थितिः तन्मते किमर्थं वक्तव्यं? तत्र वृत्त्यार्थबोधकत्वं नापेक्षते। बोधे विशेषकः सादृश्यादुपस्थितस्यापि पदार्थस्य शाब्दबोधे भानम् अङ्गीक्रियते इति इतरे आक्षिपन्ति। तत्र विशिष्टः मया कार्यकारणभावः अतिरिक्तः कल्पितः इति शब्दरत्नकारः वदति। अवगतं वा? वृत्त्या तस्य इदानीम् अत्र न भाति इति अहं न वदामि, परन्तु यदा कल्प्यते विरुद्धे यत्र अस्माकम् अनुपपत्तिरस्ति तत्र कल्पनीयं। यत्र अनुपपत्तिर्नास्ति तत्र किमर्थं कल्पनीयं? नापेक्षते।